श्री सूर्यग्रहोपनिषद्भावितस्तोत्रम्। सूर्यं स्वप्रकाशं तं सच्चिदानन्दविग्रहम् जगद्दीपं जगन्नाथं सवितारं नमाम्यहम्। आदित्यं भास्करं देवम् अखिलाण्डप्रकाशकम् हृदाकाशविहारं तं हिरण्यगर्भमाश्रये। यस्य भासा जगत्सर्वं दृश्यते च प्रकाशते यदभावेन किञ्चित् स्यात् तत्तेजः परमं महत्। न सूर्यः केवलं भानुः न च तापप्रदो ग्रहः प्रज्ञानघनरूपो यः सात्मा परमेश्वरः। गायत्री हृदयावासं वेदत्रयविलोचनं प्राणशक्तिमयं देवं प्रणमामि दिवाकरम्। योऽन्तर्भाति भूतेषु चक्षुरूपेण केवलम् ज्ञानदीपप्रबोधार्थं तं सूर्यं प्रणमाम्यहम्। कालचक्रप्रवर्तारं कर्मसाक्षिणमव्ययम् अहर्निशविभागज्ञम् आदित्यं शरणं गतः। रथस्थं सप्तहयगं रश्मिजालसमन्वितं लोकत्रयपथाधीशं भास्करं भावयाम्यहम्। नाडीमध्ये सुषुम्नाख्ये तेजो बिन्दुं सनातनं योगिनोऽयं सदा ध्यायेत् निर्विकल्पं निरामयम्। अज्ञानतिमिरं घोरं रोगशोकभयादिकं नाशयाशु जगन्नाथ सहस्रकिरण प्रभो। आरोग्यं देहि मे भालो बलं बुद्धिं च देहि मे तेजकीर्तिं च आयुष्यं देहि मे लोकभावना। उपनिषत्सु यद्गुह्यं ज्योतिर्ज्योतिः परात्परं तदेव सूर्यदेवाख्यं तदेवामृतमव्ययम्। प्रत्यगात्मप्रकाशार्थं हृदि पद्मे व्यवस्थितं साक्षिचैतन्यरूपं तं सूर्यनारायणं भजे। ओमादित्याय विद्महे दिवाकराय धीमहि तन्नः सूर्यः प्रचोदयात्। फलश्रुतिः य इदं पठते नित्यं प्रातः काले समाहितः आरोग्यं दीर्घवायुष्यं तेजः सौख्यं च विन्दति। पितृदोषक्षयं चैव चक्षुःशक्तिविवर्धनम् आत्मज्ञानप्रबोधश्च भवेत् तस्य न संशयः। इति श्री सूर्यग्रहोपनिषद्भावित स्तोत्रम् सम्पूर्णम्।